ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्याः द्वितीयभागस्य 18 पाठः। 18 अकारान्तः पुल्लिङ्गः 18 शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनम्। 18 विशेषणं पाठः विशेष्यः। 8 च 10 च 18 अष्टादशानां पूरणः 18 18वां पाठ। षठे शाठ्यं समाचरेत्। षठे अकारान्तः पुल्लिङ्गः षठशब्दः सप्तमी विभक्तिः एकवचनं। शाठ्यम् अकारान्तः नपुंसकलिङ्गः शाठ्यशब्दः द्वितीया विभक्तिः एकवचनं। समाचरेत् सम्पूर्वक चरगतिभक्षणयोः धातुः लङ् विधिलिङ् लकार प्रथमपुरुषः एकवचनं। षठस्य भावः कर्म वा शाठ्यम। धूर्त के साथ धूर्तता का व्यवहार करना चाहिए। अथैकदा सरितस्तीरमगच्छत् कश्चित् जम्बूकः। अथ अव्ययः एकदा अव्ययः सरितः तकारान्तः स्त्रीलिङ्गः सरित् शब्दः षष्ठी विभक्तिः एकवचनं। तीरम् अकारान्तः नपुंसकलिङ्गः तीरशब्दः द्वितीया विभक्तिः एकवचनम्। अगच्छत् गम्लरे गतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं। कश्चित् अव्ययः जम्बूकः अकारान्तः पुल्लिङ्गः जम्बूकशब्दः प्रथमा विभक्तिः एकवचनं। कश्चित् विशेषणं जम्बूकः विशेष्यः। एक बार कोई सियार नदी के तट पर गया। तत्र च जले स्थित्वा मुहुर्मुहुर्मत्स्यान् भक्षयन्नासीत् कोऽपि सारसः। तत्र अव्ययः च अव्ययः जले अकारान्तः नपुंसकलिङ्गः जलशब्दः सप्तमी विभक्तिः एकवचनं। स्थित्वा अव्ययः मुहुर्मुहुरव्ययः मत्स्यान् अकारान्तः पुल्लिङ्गः मत्स्यशब्दः द्वितीया विभक्तिः बहुवचनं। भक्षयन् तकारान्तः पुल्लिङ्गः भक्षयत् शब्दः प्रथमा विभक्तिः एकवचनम्। आसीत् असभुवि धातुः लङ्लकार प्रथमपुरुषः एकवचनं। कः सर्वनाम पुल्लिङ्गः किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः सारसः अकारान्तः पुल्लिङ्गः सारसशब्दः प्रथमा विभक्तिः एकवचनं। कः विशेषणं सारसः विशेष्यः। और वहाँ जल में खड़े होकर कोई सारस बार बार मछलियों को खा रहा था। तीरस्थम जम्बूकम दृष्ट्वा स तस्मै प्रायच्छत् कतिपयान् मत्स्यान्। तीरस्थम अकारान्तः पुल्लिङ्गः तीरस्थ शब्दः द्वितीया विभक्तिः एकवचनं। जम्बूकम अकारान्तः पुल्लिङ्गः जम्बूकशब्दः द्वितीया विभक्तिः एकवचनं। दृष्ट्वा अव्ययः सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। तस्मै सर्वनाम पुल्लिङ्ग तत् शब्दः चतुर्थी विभक्तिः एकवचनं। प्रायच्छत् प्रपूर्वक दानदाने धातुः लङ्लकार प्रथमपुरुषः एकवचनं। कतिपयान् अकारान्तः पुल्लिङ्गः कतिपय शब्दः द्वितीया विभक्तिः बहुवचनं। मत्स्यान् अकारान्तः पुल्लिङ्गः मत्स्यशब्दः द्वितीया विभक्तिः बहुवचनं। तीरस्थं विशेषणं जम्बूकं विशेष्यः। कतिपयान् विशेषणं मत्स्यान् विशेष्यः। तीरे तिष्ठति इति तीरस्थः तं तीरस्थं। तट में स्थित सियार को देखकर वह उसके लिए कुछ मछलियों को दिया। इत्थम तयोर जम्बूक सारसयोः संज्ञाता मैत्री। इत्थम अव्ययः तयोः सर्वनाम पुल्लिङ्ग तत् शब्दः सप्तमी विभक्तिः द्विवचनं। जम्बूक सारसयोः अकारान्तः पुल्लिङ्गः जम्बूक सारस शब्दः सप्तमी विभक्तिः द्विवचनं। संज्ञाता आकारान्तः स्त्रीलिङ्गः संज्ञाता शब्दः प्रथमा विभक्तिः एकवचनं। मैत्री ईकारान्तः स्त्रीलिङ्गः मैत्री शब्दः प्रथमा विभक्तिः एकवचनं। तयोः विशेषणं जम्बूकसारसयोः विशेष्यः। संजाता विशेषणं मैत्री विशेष्यः। जम्बूकश्च सारसश्च जम्बूकसारसौ तयोः जम्बूकसारसयोः। इस प्रकार उन दोनों सियार और सारस में मैत्री हुई। तत्रागच्छत् जम्बूकः प्रत्यहम् अभक्षयच्च मत्स्यान्। तत्र अव्ययः आगच्छत् आङ्पूर्वक गम्लरे गतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं। जम्बूकः अकारान्तः पुल्लिङ्गः जम्बूकशब्दः प्रथमा विभक्तिः एकवचनं। प्रत्यहम् अव्ययः अभक्षयत्
भक्ष अदने धातुः लङ्लकार प्रथमपुरुषः एकवचनं च अव्ययः मत्स्यान्। अकारान्तः पुल्लिङ्गः मत्स्य शब्दः द्वितीया विभक्तिः बहुवचनं। वहाँ सियार प्रतिदिन आया और मछलियों को खाया। अनन्तरं स्वभावकुटिलत्वात् स श्रीकालः कदाचित् अचिन्तयत्। अनन्तरम् अव्ययः स्वभावकुटिलत्वात् अकारान्तः नपुंसकलिङ्ग स्वभावकुटिलत्वशब्दः पञ्चमी विभक्तिः एकवचनं सः सर्वनामपुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं श्रीकालः अकारान्तः पुल्लिङ्गः श्रीकालशब्दः प्रथमा विभक्तिः एकवचनं कदाचित् अव्ययः अचिन्तयत् चिति संज्ञाने धातुः लङ्लकार प्रथमपुरुषः एकवचनं सः विशेषणं श्रीकालः विशेष्यः। स्वभावेन कुटिलः स्वभावकुटिलः स्वभावकुटिलस्य भावः स्वभावकुटिलत्वं तस्मात् स्वभावकुटिलत्वात्। बाद में स्वभाव से कुटिल होने के कारण वह सियार किसी समय सोचा, लघूनेव मत्स्यान् असौ ददाति मह्यं स्वयं तो भक्षयति पृथुतरान्। लघून् उकारान्तः पुल्लिङ्गः लघुशब्दः द्वितीया विभक्तिः बहुवचनम् एव अव्ययः मत्स्यान् अकारान्तः पुल्लिङ्गः मत्स्यशब्दः द्वितीया विभक्तिः बहुवचनम् असौ सर्वनामपुल्लिङ्ग अदत् शब्दः प्रथमा विभक्तिः एकवचनं ददाति डुदाय दाने धातुः लट्लकार प्रथमपुरुषः एकवचनं मह्यं सर्वनाम अस्मत् शब्दः चतुर्थी विभक्तिः एकवचनं स्वयं अव्ययः तु अव्ययः भक्षयति भक्ष अदने धातुः लट्लकार प्रथमपुरुषः एकवचनं पृथुतरान् अकारान्तः पुल्लिङ्गः पृथुतर शब्दः द्वितीया विभक्तिः बहुवचनं लघून् विशेषणं मत्स्यान् विशेष्यः पृथुतरान् विशेषणं। वह मुझे छोटे ही मछलियों को देता है और स्वयं बड़े मछलियों को खाता है। अतः केनाप्युपायेन नेष्यामि तं जनस्य उपहास्यताम् इति। अतः अव्ययः केन सर्वनामपुल्लिङ्ग किं शब्दः तृतीया विभक्तिः एकवचनम् अपि अव्ययः उपायेन अकारान्तः पुल्लिङ्गः उपाय शब्दः तृतीया विभक्तिः एकवचनं नेष्यामि णीय प्रापणे धातुः लृट् लकार उत्तमपुरुषः एकवचनं तं सर्वनामपुल्लिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं जनस्य अकारान्तः पुल्लिङ्गः जनशब्दः षष्ठी विभक्तिः एकवचनम् उपहास्यताम् आकारान्तः स्त्रीलिङ्गः उपहास्यता शब्दः द्वितीया विभक्तिः एकवचनम् इति अव्ययः। केन विशेषणम् उपायेन विशेष्यः। अतः किसी भी प्रकार किसी भी उपाय से उसको लोगों का उपहास का पात्र बनाऊंगा ऐसा। तदनुरोधाद एकस्मिन् दिने स श्रीकालः तं सारसं गृहे भोजनाय न्यमन्त्रयत। तदनुरोधात् अकारान्तः पुल्लिङ्गः तदनुरोध शब्दः पञ्चमी विभक्तिः एकवचनम् एकस्मिन् सर्वनाम नपुंसकलिङ्ग एकशब्दः सप्तमी विभक्तिः एकवचनं दिने अकारान्तः नपुंसकलिङ्ग दिनशब्दः सप्तमी विभक्तिः एकवचनं सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं श्रीकालः अकारान्तः पुल्लिङ्गः श्रीकालशब्दः प्रथमा विभक्तिः एकवचनं तं सर्वनाम पुल्लिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं सारसम् अकारान्तः पुल्लिङ्गः सारसशब्दः द्वितीया विभक्तिः एकवचनं गृहे अकारान्तः नपुंसकलिङ्ग गृहशब्दः सप्तमी विभक्तिः एकवचनं भोजनाय अकारान्तः नपुंसकलिङ्ग भोजनशब्दः चतुर्थी विभक्तिः एकवचनं न्यमन्त्रयत निपूर्वक मत्रिगुप्तपरिभाषणे धातुः लङ्लकार प्रथमपुरुषः एकवचनम् एकस्मिन् विशेषणं दिने विशेष्यः सः विशेषणं श्रीकालः विशेष्यः तं विशेषणं सारसं विशेष्यः। उस अनुरोध से वह सियार एक दिन उस सारस को घर में भोजन के लिए निमंत्रण दिया। तेन सारसेन स्वीकृतं तद्वचनं विमलात्मना। तेन सर्वनाम पुल्लिङ्ग तत् शब्दः तृतीया विभक्तिः एकवचनं सारसेन अकारान्तः पुल्लिङ्गः सारसशब्दः तृतीया विभक्तिः एकवचनं स्वीकृतम् अकारान्तः नपुंसकलिङ्ग स्वीकृतशब्दः प्रथमा विभक्तिः एकवचनं तद्वचनम् अकारान्तः नपुंसकलिङ्ग तद्वचनशब्दः प्रथमा विभक्तिः एकवचनं विमलात्मना। नकारान्तः पुल्लिङ्गः विमलात्मन् शब्दः तृतीया विभक्तिः एकवचनं तेन विशेषणं सारसेन विशेष्यः स्वीकृतं विशेषणं तद्वचनं विशेष्यः।
विमलात्मना, तस्य वचनं तद्वचनं, विमलः आत्मा यस्य सः विमलात्मा तेन विमलात्मना। उस सारस के द्वारा उसका वचन शुद्ध मन से स्वीकृत किया गया। ततः किंचित पायसम स्थाल्यां निधाय सह जम्बूकः परिहासकाम्यया तत्पात्रं तस्य पुरतो स्थापयत्। ततः अव्ययः किंचित अव्ययः पायसम अकारान्तः नपुंसकलिंग पायस शब्दः द्वितीया विभक्तिः एकवचनं, स्थाल्याम् ईकारान्तः स्त्रीलिंगः स्थाली शब्दः सप्तमी विभक्तिः एकवचनं, निधाय अव्ययः सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं, जम्बूकः अकारान्तः पुल्लिंगः जम्बूक शब्दः प्रथमा विभक्तिः एकवचनं, परिहासकाम्यया आकारान्तः स्त्रीलिंगः परिहासकाम्या शब्दः तृतीया विभक्तिः एकवचनं, तत्पात्रम् अकारान्तः नपुंसकलिंग तत्पात्र शब्दः द्वितीया विभक्तिः एकवचनं, तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं, पुरतः अव्ययः अस्थापयत् स्थापि धातुः लङ् लकार प्रथमपुरुषः एकवचनं। किंचित विशेषणं पायसं विशेष्यः, सह विशेषणं जम्बूकः विशेष्यः। उसके बाद वह सियार थोड़े खीर को थाली में रखकर परिहास की कामना से उस पात्र को उसके आगे रखा। तस्माद् उत्तानात् पात्रात् क्षीरलवमपि आस्वादयितुं न क्षमो भवत् स बकः। तस्मात् सर्वनाम नपुंसकलिंग तत्शब्दः पंचमी विभक्तिः एकवचनम्, उत्तानात् अकारान्तः नपुंसकलिंग उत्तान शब्दः पंचमी विभक्तिः एकवचनं, पात्रात् अकारान्तः नपुंसकलिंग पात्र शब्दः पंचमी विभक्तिः एकवचनं, क्षीरलवम् अकारान्तः नपुंसकलिंग क्षीरलव शब्दः द्वितीया विभक्तिः एकवचनम्, अपि अव्ययः आस्वादयितुम् अव्ययः न अव्ययः क्षमः अकारान्तः पुल्लिंगः क्षम शब्दः प्रथमा विभक्तिः एकवचनम्, अभवत् भूसत्तायां धातुः लङ् लकार प्रथमपुरुषः एकवचनं, सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं, बकः अकारान्तः पुल्लिंगः बक शब्दः प्रथमा विभक्तिः एकवचनं। तस्मात् उत्तानात् विशेषणे पात्रात् विशेष्यः, क्षमः सः विशेषणे बकः विशेष्यः। क्षीरस्य लवं क्षीरलवं तत् क्षीरलवं। वह बगुला उस विस्तृत पात्र से थोड़ा भी स्वाद लेने को समर्थ नहीं हुआ। श्रीगालस्तु क्षिप्रं तत्सर्वम् अलेट्, श्रीगालः अकारान्तः पुल्लिंगः श्रीगाल शब्दः प्रथमा विभक्तिः एकवचनं, तु अव्ययः क्षिप्रम् अकारान्तः नपुंसकलिंग क्षिप्र शब्दः प्रथमा विभक्तिः एकवचनं, तत् सर्वनाम नपुंसकलिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं, सर्वं सर्वनाम नपुंसकलिंग सर्वशब्दः द्वितीया विभक्तिः एकवचनम्, अलेट् लिह आस्वादने धातुः लङ् लकार प्रथमपुरुषः एकवचनं। सियार तो उस सब को शीघ्र ही चाट गया। तेन व्रीडाभिभूतः सोऽतिथिः सत्वरं गृहमडयत। तेन सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः एकवचनं, व्रीडाभिभूतः अकारान्तः पुल्लिंगः व्रीडाभिभूत शब्दः प्रथमा विभक्तिः एकवचनं, सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनम्, अतिथिः इकारान्तः पुल्लिंगः अतिथि शब्दः प्रथमा विभक्तिः एकवचनं, सत्वरम् अव्ययः गृहम् अकारान्तः नपुंसकलिंग गृह शब्दः द्वितीया विभक्तिः एकवचनं, अडयत डीङ् विहाय सागतौ धातुः लङ् लकार प्रथमपुरुषः एकवचनं। व्रीडाभिभूतः सः विशेषणे अतिथिः विशेष्यः। उससे लज्जित हुआ वह अतिथि शीघ्र ही घर की ओर उड़ गया। क्रोष्टुस्तत् कौटिल्यं न कदापि व्यस्मरत् सारसः। क्रोष्टुः उकारान्तः पुल्लिंगः क्रोष्टु शब्दः षष्ठी विभक्तिः एकवचनं, तत् सर्वनाम नपुंसकलिंग तत् शब्दः द्वितीया विभक्तिः एकवचनं, कौटिल्यम् अकारान्तः नपुंसकलिंग कौटिल्य शब्दः द्वितीया विभक्तिः एकवचनं, न अव्ययः कदा अव्ययः अपि अव्ययः व्यस्मरत् विपूर्वक स्मृति आध्याने धातुः लङ् लकार प्रथमपुरुषः एकवचनं, सारसः अकारान्तः पुल्लिंगः सारस शब्दः प्रथमा विभक्तिः एकवचनं, तत् विशेषणं कौटिल्यं विशेष्यः। कुटिलस्य भावः कौटिल्यं तत् कौटिल्यं। बगुला उस सियार की कुटिलता को कभी नहीं भूला। ततः कतिपयैर्दिवसैः स तं भोजनार्थम् आहूतवान्। ततः अव्ययः कतिपयैः
अकारान्तः पुल्लिङ्गः कतिपयशब्दः तृतीया विभक्तिः बहुवचनं दिवसः दिवसैः अकारान्तः पुल्लिङ्गः दिवसशब्दः तृतीया विभक्तिः बहुवचनं सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं तं सर्वनामपुल्लिङ्ग तत्शब्दः द्वितीया विभक्तिः एकवचनं भोजनार्थम् अव्ययः आहूतवान् तकारान्तः पुल्लिङ्गः आहूतवत् शब्दः प्रथमा विभक्तिः एकवचनं कतिपयैः विशेषणं दिवसैः विशेष्यः। उसके बाद वह कुछ दिनों के बाद उसको भोजन के लिए बुलाया। आम्ररसम आलिंजरे निक्षिप्य न्यदधाच्च तस्याभ्यागतस्य पुरतः। आम्ररसम अकारान्तः पुल्लिङ्गः आम्ररस शब्दः द्वितीया विभक्तिः एकवचनम् आलिंजरे अकारान्तः नपुंसकलिङ्गः आलिंजरशब्दः सप्तमी विभक्तिः एकवचनं निक्षिप्य अव्ययः न्यदधात् निपूर्वक रुधाय धारणपोषणयोः धातुः लङ् लकार प्रथमपुरुषः एकवचनं च अव्ययः तस्य सर्वनामपुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनम् अभ्यागतस्य अकारान्तः पुल्लिङ्गः अभ्यागतशब्दः षष्ठी विभक्तिः एकवचनं पुरतः अव्ययः तस्य विशेषणम् अभ्यागतस्य विशेष्यः। आम्रस्य रसः आम्ररसः तम् आम्ररसम्। आम के रस को मिट्टी के घड़े में रखकर उस अभ्यागत के सामने रखा। उन्नतः असौ घटः प्रतनुश्चासीत् तस्य कंठः। उन्नतः अकारान्तः पुल्लिङ्गः उन्नतशब्दः प्रथमा विभक्तिः एकवचनम् असौ सर्वनामपुल्लिङ्ग तत्शब्दः अदस् शब्दः प्रथमा विभक्तिः एकवचनं घटः अकारान्तः पुल्लिङ्गः घटशब्दः प्रथमा विभक्तिः एकवचनं प्रतनुः उकारान्तः पुल्लिङ्गः प्रतनुशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः आसीत् असभुवि धातुः लङ्लकार प्रथमपुरुषः एकवचनं तस्य सर्वनामपुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं कण्ठः अकारान्तः पुल्लिङ्गः कण्ठशब्दः प्रथमा विभक्तिः एकवचनम्। उन्नतः असौ विशेषणे घटः विशेष्यः प्रतनुः विशेषणं कण्ठः विशेष्यः। वह घड़ा ऊंचा और उसका कंठ सकड़ा था। जम्बूकस्य मुखप्रवेशस्य नाभवत् तत्र अवकाशः। जम्बूकस्य अकारान्तः पुल्लिङ्गः जम्बूकशब्दः षष्ठी विभक्तिः एकवचनं मुखप्रवेशस्य अकारान्तः पुल्लिङ्गः मुखप्रवेशशब्दः षष्ठी विभक्तिः एकवचनं न अव्ययः अभवत् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं तत्र अव्ययः अवकाशः अकारान्तः पुल्लिङ्गः अवकाशशब्दः प्रथमा विभक्तिः एकवचनं। मुखस्य प्रवेशः मुखप्रवेशः तस्य मुखप्रवेशस्य। सियार के मुख प्रवेश के लिए उसमें स्थान नहीं था। ततः स बकः आत्मनो दीर्घां चंचुं घटान्तः प्रवेश्य एवं खादितव्यमिति न्यदर्शयत् तस्मै। ततः अव्ययः सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं बकः अकारान्तः पुल्लिङ्गः बकशब्दः प्रथमा विभक्तिः एकवचनम् आत्मनः नकारान्तः पुल्लिङ्गः आत्मन शब्दः षष्ठी विभक्तिः एकवचनं दीर्घाम् आकारान्तः स्त्रीलिङ्गः दीर्घा शब्दः द्वितीया विभक्तिः एकवचनं चंचुम् उकारान्तः स्त्रीलिङ्गः चंचु शब्दः द्वितीया विभक्तिः एकवचनं घटान्तः अव्ययः प्रवेश्य अव्ययः एवं अव्ययः खादितव्यम् अकारान्तः नपुंसकलिङ्गः खादितव्य शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः न्यदर्शयत् निपूर्वक दर्शि धातुः लङ्लकार प्रथमपुरुषः एकवचनं तस्मै सर्वनामपुल्लिङ्ग तत्शब्दः चतुर्थी विभक्तिः एकवचनं। सः विशेषणं बकः विशेष्यः। दीर्घां विशेषणं चंचुं विशेष्यः। उसके बाद वह बकुला अपने लंबी चोंच को घड़े के अंदर प्रवेश करके ऐसा खाना चाहिए ऐसा उसको दिखाया। अनेन क्रमेण स्वयमेव स यथेष्टं निपीतवान् तम आम्ररसम्। अनेन सर्वनाम पुल्लिंग इदं शब्दः तृतीया विभक्तिः एकवचनं क्रमेण अकारान्तः पुल्लिङ्गः क्रमशब्दः तृतीया विभक्तिः एकवचनं स्वयं अव्ययः एव अव्ययः सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं यथेष्टम् अव्ययः निपीतवान् तकारान्तः पुल्लिङ्गः निपीतवत् शब्दः प्रथमा विभक्तिः एकवचनं तं सर्वनाम पुल्लिंग तत्शब्दः
द्वितीया विभक्तिः एकवचनम्। आम्ररसम् अकारान्तः पुल्लिङ्गः आम्ररसशब्दः द्वितीया विभक्तिः एकवचनम्। अनेन विशेषणं क्रमेण विशेष्यः। तं विशेषणम आम्ररसम विशेष्यः। इस क्रम से वह स्वयं ही यथेष्ट उस आम्ररस को पिया। तस्य प्राशन काले ये बिन्दवः घटस्योपरि पतिताः तानेव वारं वारम् आलिह्य समाहितो भवत् स वञ्चकः। तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं। प्राशन काले अकारान्तः पुल्लिंगः प्राशन काल शब्दः सप्तमी विभक्तिः एकवचनं। ये सर्वनाम पुल्लिंग यत् शब्दः प्रथमा विभक्तिः बहुवचनं। बिन्दवः उकारान्तः पुल्लिंग बिन्दु शब्दः प्रथमा विभक्तिः बहुवचनं। घटस्य अकारान्तः पुल्लिंगः घट शब्दः षष्ठी विभक्तिः एकवचनम्। उपरि अव्ययः। पतिताः अकारान्तः पुल्लिंगः पतित शब्दः प्रथमा विभक्तिः बहुवचनं। तान् सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः बहुवचनम्। एव अव्ययः वारं वारम् अव्ययः। आलिह्य अव्ययः। समाहितः अकारान्तः पुल्लिंगः समाहित शब्दः प्रथमा विभक्तिः एकवचनम्। अभवत् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं। सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं। वञ्चकः अकारान्तः पुल्लिंगः वञ्चक शब्दः प्रथमा विभक्तिः एकवचनम्। ये विशेषणं बिन्दवः विशेष्यः। सः विशेषणं वञ्चकः विशेष्यः। प्राशनस्य कालः प्राशनकालः तस्मिन् प्राशनकाले। उसके खाने के समय जो बिंदु घड़े के ऊपर गिरे उन्हीं को बार बार चाटकर वह ठगी संतुष्ट हुआ। परम हृदि क्रोधेन आसीत् भृशं संतप्तः। परम अव्ययः हृदि। तकारान्तः पुल्लिंगः हृत् शब्दः सप्तमी विभक्तिः एकवचनं। क्रोधेन अकारान्तः पुल्लिंगः क्रोध शब्दः तृतीया विभक्तिः एकवचनम्। आसीत् असभुवि धातुः लङ्लकार प्रथमपुरुषः एकवचनं। भृशम् अकारान्तः नपुंसकलिंग भृश शब्दः प्रथमा विभक्तिः एकवचनं। संतप्तः अकारान्तः पुल्लिंगः संतप्त शब्दः प्रथमा विभक्तिः एकवचनम्। पर हृदय में क्रोध से बहुत संतप्त था। अपि मधुरोयम आम्ररसः। अपि अव्ययः मधुरः अकारान्तः पुल्लिंगः मधुर शब्दः प्रथमा विभक्तिः एकवचनम्। अयं सर्वनाम पुल्लिंग इदं शब्दः प्रथमा विभक्तिः एकवचनम्। आम्ररसः अकारान्तः पुल्लिंगः आम्ररस शब्दः प्रथमा विभक्तिः एकवचनम्। मधुरः अयं विशेषणे आम्ररसः विशेष्यः। क्या यह आम्ररस मधुर था? पर्याप्तं च तव भोजनं जातमिति सारसेन सोत्प्रासं पृष्टोऽसौ क्रोष्टा विलक्षो भूत्वा निर्गतः तस्मात् स्थानात्। पर्याप्तम् अकारान्तः नपुंसकलिंग पर्याप्त शब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः तव सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः एकवचनं। भोजनम् अकारान्तः नपुंसकलिंग भोजन शब्दः प्रथमा विभक्तिः एकवचनं। जातम् अकारान्तः नपुंसकलिंग जात शब्दः प्रथमा विभक्तिः एकवचनम्। इति अव्ययः। सारसेन अकारान्तः पुल्लिंगः सारस शब्दः तृतीया विभक्तिः एकवचनं। स्वोत्प्रासम् अव्ययः। पृष्ठः अकारान्तः पुल्लिंगः पृष्ठ शब्दः प्रथमा विभक्तिः एकवचनम्। असौ सर्वनाम पुल्लिंग अदस् शब्दः प्रथमा विभक्तिः एकवचनं। क्रोष्टा उकारान्तः पुल्लिंगः क्रोष्टु शब्दः प्रथमा विभक्तिः एकवचनं। विलक्षः अकारान्तः पुल्लिंगः विलक्ष शब्दः प्रथमा विभक्तिः एकवचनं। भूत्वा अव्ययः। निर्गतः अकारान्तः पुल्लिंगः निर्गत शब्दः प्रथमा विभक्तिः एकवचनं। तस्मात् सर्वनाम नपुंसकलिंग तत्शब्दः पंचमी विभक्तिः एकवचनं। स्थानात् अकारान्तः नपुंसकलिंग स्थान शब्दः पंचमी विभक्तिः एकवचनं। पर्याप्तं जातं विशेषणे भोजनं विशेष्यः। पृष्ठः असौ विशेषणे क्रोष्टा विशेष्यः। तेरा भोजन पर्याप्त हुआ? ऐसा सारस के द्वारा परिहास के साथ पूछा गया वह सियार लज्जित होकर उस स्थान से निकल गया। स्वकृतस्यैव शब्दस्य प्रतिध्वनिः श्रूयतेऽन्यत्र। स्वकृतस्य अकारान्तः पुल्लिंगः स्वकृत शब्दः षष्ठी विभक्तिः एकवचनम्। एव अव्ययः
शब्दस्य अकारान्तः पुल्लिङ्गः शब्दशब्दः षष्ठी विभक्तिः एकवचनं प्रतिध्वनिः इकारान्तः पुल्लिङ्गः प्रतिध्वनिशब्दः प्रथमा विभक्तिः एकवचनं श्रूयते श्रुश्रवणे धातुः लट् लकार प्रथमपुरुषः एकवचनम् अन्यत्र अव्ययः स्वकृतस्य विशेषणं शब्दस्य विशेष्यः। अपने द्वारा किए हुए शब्द की ही प्रतिध्वनि अन्यत्र सुनाई पड़ता है। इति अष्टादशः पाठः।